Namaste devotees. Today it is Dhanteras. This day is the day to worship Lord Kubera and Mother Goddess Lakshmi. In this video, I have chanted a very powerful Lord Kubera mantra. By listening to this powerful mantra today with faith and devotion for 108 times each in the morning and evening, financial problems will be solved. Luxurious life will be obtained, blessings of Lord Kubera will be obtained, and protection will also be obtained to the devotees. Today, don't forget to worship Lord Kubera and Mother Goddess Lakshmi. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also, comment as Om Shri Kuberaya Namaha. कुबेरो धनद श्रीदः राजराजो धनेश्वरः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः। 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 कुबेरो धनद श्रीदः राजराजो धनेश्वरः दिव्यलक्षणसम्पन्नो। दीनार्तिजनरक्षकः। कुबेरो धनद श्रीदः राजराजो धनेश्वरः दिव्यलक्षणसम्पन्नो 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 दीनार्तिजनरक्षकः। कुबेरो धनद श्रीदः राजराजो धनेश्वरः। दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः। कुबेरो धनद श्रीदः राजराजो धनेश्वरः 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 दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः। कुबेरो धनदा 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 श्रीदः राजराजो धनेश्वरः। दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः। कुबेरो धनद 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 श्रीदः राजराजो धनेश्वरः। दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः।